നമസ്തേ പ്രിയ പ്രേക്ഷകാः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी कर्णाटकराज्यात् केरळराज्यं प्रति अनधिकृतरीत्या रेखां विना आनीतानि 2.65 कोटि रूप्यकाणि कण्णूर्मण्डले काल्टक्स् देशे रक्षिपुरुषसङ्घः न्यग्रहीत् तलचेरी ASP रक्षिपुरुषसङ्घमेधाविनं प्रति लब्धं रहस्यसन्देशस्य पश्चात्तले एव कार्यानस्य रहस्य अट्टायां निक्षिप्तम् एतत् बृहत् धनं रक्षिपुरुष अधिकारिभिः दृष्टम् अस्ति। 250 रूप्यकाणि एव दृष्टाः सन्ति। धनस्रोतसः रेखां प्रदर्शयितुं निगृहीतौ द्वौ युवानौ असमर्थौ अभवताम्। विधानसभा निर्वाचनमनुबन्ध्य अनधिकृत धनानाम् उन्मादवस्तूनां च प्रवाहः कर्णाटकराज्यात् केरळराज्यं प्रति सम्भवेत् इति रहस्यनिर्देशस्य पश्चात्तले एव रक्षिपुरुषसङ्घः अनयोः विषयोः जाग्रतावस्थायामेव आसीत्। विषुमहोत्सवम् अनुबन्ध्य उत्तरमलबार्देशे प्रमुखमन्दिरेषु उत्सवानां दिनानि एव आयान्ति। तलश्शेरी तिरुवङ्गाड श्रीरामस्वामी मन्दिरे, चेरुकुന്ന് अन्नपूर्णेश्वरी मन्दिरे, एडक्काड श्री महाविष्णु मन्दिरे च उत्सवस्य केतोः आरोहणं सम्पन्नमभवत्। एकवारं यावत् दैर्घ्ययुक्ते उत्सवे तिडम्बुनृत्तं, तायम्बक, मेळवाद्योपकरणानां विन्यासानि, सोपानसङ्गीत, गानं, नृत्यानि, ओट्टन्तुळ्ळल्, आयोधनकलाः, गजानाम् आनयनं, घोषक्रगजानां प्रयोगः च विशेषेण भवेयुः। विषुमहोत्सवात् परम् उत्सवानां विरामः अस्मिन् वर्षे भवेयुश्च। धन्यवादः।